पर्यन्तम् आगतम् अस्माकम् ह्यः वयं केश अश्वाभ्यां यञ्छावन्यतरस्याम् इति सूत्रपर्यन्तं वयं पठितवन्तः। किमस्ति? केशाश्वाभ्यां याञ्छावन्यतरस्याम् इति एतत् सूत्रम्। केशाश्वाभ्यां याञ्छावन्यतरस्याम् इति सूत्रपर्यन्तम् अस्माकं ह्यः अभवत्। तत्र पक्षे ठगणौ इत्यपि उक्तं। कैश्यं, कैशिकम्, अश्वीयम्, आश्वम् इति आसीत्। रैट्? तदनन्तरम् अग्रिमं सूत्रमस्ति पाशादिभ्यो यः इति सूत्रम्। पाशादिभ्यो यः, पाशादिभ्यो यः इति सूत्रम्। पाशादिभ्यो यः इति सूत्रे तत्र यः तस्य समूहः इति तत्र कः प्रत्ययः यः प्रत्ययविधायकं सूत्रमस्ति। यः पाशादिभ्यो यः विधेयांशः, यः विधेयांशः, यः प्रत्ययः कस्मिन् अर्थे? इदानीम् अस्माकं समूहः इत्यर्थः चलति खलु, तस्य समूहः, समूहार्थे चलति, तस्य समूहः, तस्य समूहः इति तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति सर्वं तत्र भवति। तर्हि पाशादिगणः, पाशादि इति गणः भवति। तस्मिन् गणे ये शब्दाः सन्ति तत्र पाशादिगणपठितशब्देभ्यः इत्यर्थः। पाशादिगणपठितशब्देभ्यः किं भवति? तस्य समूहे इत्यर्थे, तस्य समूहः इत्यर्थे किं भवति? तत्र यः प्रत्ययः भवति इत्यर्थः, यः प्रत्ययः भवति। पाशादिगणः अपि तत्र स्यात् भवतां पुस्तके। खण्डिकादिभ्यश्च इति वयं दृष्टवन्तः। खण्डिकादिभ्यश्च तदनन्तरं पाश, तृण, धूम, वात, अंगार, पाटल, पोत, गल, पिटक, पिटाक, शकट, हल, नट, वन इति एते शब्दाः किं पाशादिगणपठितशब्दाः। एतेभ्यः शब्देभ्यः तस्य समूहः इत्यर्थे यः प्रत्ययः भवति इत्यर्थः। तत्र यः प्रत्ययः भवति सामान्यतः स्त्रीलिङ्गशब्दाः तत्र एते सर्वे। तत्र पाशानां यदा प्रथमशब्दः अस्ति पाश्या इति शब्दः। पाश्या, पाश्या इति शब्दः, पाश्या इति शब्दः। पाश्या इति शब्दस्य किमस्ति? तत्र पाशानां समूहः। पाशानाम् इत्युक्ते तृणानां समूहः इत्यर्थः। पाश इत्युक्ते तृणम् इत्यर्थः। एकनिमेषः। पाशः इति तृणानां न, पाशः इति क्षम्यतां, पाशानाम् इत्युक्ते पाशः नाम जालः, क्षम्यतां, जालः, नेट् इति वदति खलु, नेट् इति जालः, पाशः जालः। तृणमिति भिन्नं, तद् अहं किञ्चित् कन्फ्यूस् अभवम्। पाशानां, तृणानां, धूमानां, वनानां, वातानां च समूहः इति विग्रहः इति अस्ति। तत्र पाशानां, तृणानां, धूमानां, वनानां, वातानां च समूहः इति तत्र विग्रह। पाशादि इत्यस्य आदिशब्दस्य तत्र एवम्
विवरणमस्ति। अस्तु नाम पाषाणाम् इत्युक्ते जालानां समूहः। पाषाणां समूहः पाश शब्दः तस्मात् य प्रत्ययः। पाश य इति स्थिते तत्र किमपि नास्ति भो, तत्र स्पष्टं। तत्र यस्य इति च इति सूत्रेण अकारलोपः पाश य पाश्य इति शब्दः भवति, प्रातिपदिकं भवति। तस्मात् प्रातिपदिकात् स्त्रीत्व विवक्षा अस्ति। अत्र स्त्रीत्व विवक्षा अस्ति इति कृत्वा किं भवति, स्त्रीत्व विवक्षा अस्ति इति कृत्वा तत्र स्त्रीत्व विवक्षा भवति, टाप् प्रत्ययः भवति। टाप् प्रत्ययः, एकनिमेषः। अकारयोः लोपः टाप्, तर्हि पाश्या इति यस्य इति च इति पाश्या इति रूपं। पाश्या इति स्त्रीलिङ्गशब्दः। पाश्या पाषाणां समूहः इत्यर्थे पाश्या इति। एवमेवं तृणानां समूहः त्रिण्या। तृणानां समूहः किं भवति, त्रिण्या इति भवति। त्रिण्या तृणानां समूहः त्रिण्या। तृणशब्दः, तृणशब्दात् य, अनेन सूत्रेण य, तृण य, यस्य इति च इति अकारलोपः तृण य, त्रिण्य। स्त्रीत्व विवक्षायाम् अजाद्यदष्टाप् इति टाप्, टकारपकारयोः लोपे त्रिण्य आ, यस्य इति च पुनः अकारलोपः त्रिण्या। त्रिण्या इति रूपं भवति। त्रिण्या इत्युक्ते तृणानां समूहः। धूमराशिः, धूमानां समूहः। धूमानां समूहः धूम्य, समानम्। इदानीं तस्य विवरणं पुनः करणीयं नास्ति। धूमानां समूहः धूम्य। धूमशब्दः, धूमशब्दात् य, धूम य, अकारलोपः धूमय, धूम्या, टाप् धूम्या। सर्वसमानप्रक्रिया इति कृत्वा इदानीम् अग्रे प्रक्रियां न वदामि। वन्या, वन्या इत्युक्ते वनानां समूहः। वन्या, वनानां समूहः इति वन्या इत्यर्थः। अनन्तरं किमस्ति, वातानां समूहः वात्या। वात्या इति महावातः, वात्या। वातानां समूहः, वातानां समूहः इति वात्या इति शब्दः। वात्या, वात य, अकारलोपः वात य, वात्य, टाप् वात्या इति भवति। वात्या इति भवति। एवम् एतस्य सूत्रस्य विवरणमस्ति। किमस्ति, पाशादिभ्यो यः इति सूत्रं। पाशादिभ्यो यः, पाश्या, त्रिण्या, धूम्या, वन्या, वात्या इति उदाहरणम्। समूहार्थः अनुवर्तते। अग्रिमं सूत्रं खल गोरथात् इति। खल गोरथात् इति तत्र अग्रिमं सूत्रं। खल गोरथात् इति। तत्रापि एवमस्ति। यः इति अनुवर्तते, यः इति अनुवर्तते, तस्य समूहः। अनन्तरं तद्धितः इत्यादि तत्र शब्दाः पुनः तत्र भवति। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति सर्वं तत्र भवति यथा पूर्वं। खलानां समूहः, गवां समूहः, रथानां समूहः,
इति समूहत्रयं तत्र। खलानां समूहः, खलः नाम तत्र द्वित्रि खलः भवति। खलः इति दुष्टः इत्यपि अर्थः अस्ति। खलः इति खलति खलः धर्मादिति, खलः इति दुष्टः इत्यर्थः अस्ति। अनन्तरं खलशब्दस्य कृषिक्षेत्रम् इत्यर्थः अस्ति। खलेभुजं, खलेभुजम् इति प्रयोगः अस्ति। खलेभुजं, खलेभुजम् इत्यत्र खलशब्दस्य यत्र धान्यादिकम् आनीय स्थापयति तद् खलम् इत्युच्यते। यदा कृषिक्षेत्रात् कर्तनं कृत्वा यदा वयं धान्यानि आनीय यत्र स्थापयामः तदपि खलम् इति अस्ति। तमालवृक्षः इत्यपि खलशब्दस्य अर्थः अस्ति। एवं भिन्न अर्थे तत्र एवं खलः इति दुष्टः इत्यर्थे अस्ति। खलः करोति दुर्वृत्तं नूनं फलति साधुषु दशाननो हरत् सीतां बन्धनं तु महोदधेः इति तत्र खलः इति अस्ति। एवं खलशब्दस्य विभिन्नाः अर्थाः सन्ति। तर्हि खलानां समूहः इत्यर्थे, खलानां समूहः इत्यर्थे खलशब्दात् या, खलशब्दात् या, खल या समान पूर्वोक्तं यथा तेन प्रकारेण अत्रापि किं भवति, खलशब्दात् तत्र सूत्रार्थः तु स्पष्टः अस्ति। तेन कारणेन अहं सूत्रार्थं न उक्तवान्, तथापि एकवारं पश्यतु। तत्र खल गो रथ एभ्यः तस्य समूहः इत्यर्थे यः स्यात् इत्यर्थः। सूत्रार्थः अत्र दत्तः अस्ति। किमस्ति तत्र खल गो रथ एभ्यः यः स्यात् इत्यर्थे खल्या गव्या रथ्या इति खलानां गवां रथानां च समूहः इति विग्रहः। यद्यपि खलादिषु एव येषां पाठो युक्तः तथापि किं भवति, उत्तरसूत्रे येषामेव अनुवृत्त्यर्थं पृथक् पाठः इति। एतस्य उत्तरसूत्रेपि अनुवृत्तिः अस्ति, तदर्थम् एतद् भिन्नं सूत्रम् आचार्येण कृतम् इत्याशयः। तत्र पश्यामः इदानीं खल्या, खलानां समूहः खल या यस्य इति च इति अकारलोपः खल या खल्या। पुनः स्त्रीत्वविवक्षायां टाप्, स्त्रीत्वविवक्षायां टाप्, टाप् प्रत्यये टकार खल्या इति। गवां समूहः गव्या, गोशब्दः, गोशब्दात् या, गो या, तत्र किमपि नास्ति। वान्तोयि प्रत्यये अवादेशः, वान्तोयि प्रत्यये इति अवादेशः गव या गव्या, तत्र गव्या, गव्या इति स्थिते पुनः टाप्, गव्या इति टाप्, स्त्रीत्वविवक्षायां टाप् प्रत्यये गव्या इति रूपं भवति। पुनः किमस्ति, रथ्या इति अपरः शब्दः। रथ्या, रथ्या इत्युक्ते रथानां समूहः इति रथ्या, रथानां समूहः इति रथ्या इति शब्दः। रथ्या इति शब्दः। तर्हि तत्रापि समानमेव, तत्र किमपि विशिष्टं किमपि नास्ति। अस्तु, तर्हि एवं त्रयः शब्दाः खल्या गव्या रथ्या इति शब्दः। तस्य समूहः इत्यर्थे अन्तिमं सूत्रमस्ति इनित्रकट्यचश्च इति सूत्रम्। इनित्रकट्यचश्च, इनित्र कट्यचः च इति एक द्विपदं सूत्रम्। इनित्रकट्यचः च, इनित्रकट्यचः च, इनित्रकट्यचः इति। तत्र वस्तुतः प्रत्ययत्रयं, तत्र इनि त्र कट्यचः इति। तत्र इनि त्र कट्यच् एते स्युः इत्यर्थः।
इनि त्र कट्यच् तर्हि अत्र अनुवृत्ति अस्ति किं खल गोरथात् इति अत्र अनुवर्तते खल गोरथात् इति अनुवर्तते तस्य समूहः तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति सर्वं भवति अत्र तत्र कथं भवति इत्युक्ते तत्र यथासङ्ख्य समानम् अनुदेशः इति उक्ते त्रयः शब्दाः अनुवर्तिताः त्रयः शब्दाः खल गो नहीं खल के शब्दाः खल गो रथ किं किम् अनुवृत्तितमस्ति खल शब्दः गो शब्दः रथ शब्दः प्रत्ययः अपि त्रयः इनि त्र कट्यच् यथासङ्ख्यमनुदेशः समानम् इत्यर्थे खल शब्दात् तस्य समूहः इत्यर्थे इनि प्रत्ययः भवति गो शब्दात् त्र प्रत्ययः भवति रथ शब्दात् कट्यच् प्रत्ययः भवति इत्यर्थः एवं भवति अर्थात् क्रमात् खलादिभ्यः क्रमात् स्युः इति उक्तम् खलादिभ्यः इनि त्र कट्यचः क्रमात् स्युः क्रमात् स्युः इत्यर्थः खलादिभ्यः क्रमात् इत्युक्ते यथासङ्ख्यम् अनुदेश समानम् इति तत्र परिभाषा यथासङ्ख्यम् अनुदेश समानाम् इति अर्थात् प्रथमस्य स्थाने प्रथमः प्रत्ययः द्वितीयस्य शब्दस्य स्थाने द्वितीयः प्रत्ययः तृतीयस्य शब्दस्य स्थाने तृतीयः प्रत्ययः इति खल शब्दादीनि गो शब्दात् त्र रथ शब्दात् कट्यच् इति त्रयः एकैकं रूपं पश्यामः खल शब्दात् खलानां समूहः इत्यर्थे खल शब्दात् इनित्र कट्यचश्च इति सूत्रेण इनि प्रत्ययः खलि खल खल इन स्त्रीत्वं लोकात् इति उक्तं स्त्रीलिङ्गशब्दः भवति एषः तर्हि किम् अस्ति तत्र तत्र खल इन यस्य च इति अकारलोपः खल इन खलिन् इति शब्दः भवति खलिन् इति प्रातिपदिकं खलिन् इति प्रातिपदिकं खलिन् इति नकारान्तशब्दः भवति चेत् स्त्रीत्व विवक्षायां नकारान्तशब्दात् स्त्रीत्व विवक्षायां ऋन्नेभ्यो ङीप् इति सूत्रं किं सूत्रं ऋन्नेभ्यो ङीप् इति ङीप् प्रत्ययः भवति स्त्री प्रत्ययः ङीप् खलिन् इति शब्दः प्रातिपदिकं तस्मात् स्त्रीत्व विवक्षायां खलिन् ङीप् लकारपकारयोः लोपे खलिन् ई खलिनी इति प्रातिपदिकं स्त्रीलिङ्ग प्रातिपदिकं खलिनी इति प्रातिपदिकम् खलिनी इति भवति खलिनी इति भवति चेत् ततः पुनः सुप्रत्यये तस्य लोपे किं भवति खलिनी इति प्रथम एकवचनं गवां समूहः इत्यर्थे इनित्र कट्यचश्च इति सूत्रेण त्र प्रत्यये गोत्र इति भवति गोत्र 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 इति भवति गोत्र
गोत्रशब्दात् टापु प्रत्ययः स्त्रीत्वविवक्षायां टापु प्रत्ययः भवति चेत् गोत्रा इति रूपं भवति, गोत्रा इति रूपं भवति। एवं तर्हि पुनः अग्रिमं किमस्ति? रथकट्या इति रूपं, रथकट्या इति रूपं, रथकट्या इति, रथकट्या इति रथानां समूहः, रथानां समूहः इत्यर्थे कट्यच्, रथ शब्दात् कट्य, रथकट्य, रथकट्य, कट्य प्रत्ययः। अहम् उक्तवान् अत्र बहु विचित्र प्रत्ययाः भवन्ति, बहु अत्र तद्धितप्रकरणं नाम प्रत्ययानां तु शताधिकप्रत्ययाः भवन्ति, अत्र उपद्विशतप्रत्ययाः भवन्ति। अस्तु, तर्हि रथकट्य इति च कट्य टाप् पुनः रथकट्या इति रूपम्। इदानीं तत्र एकं वार्तिकमस्ति यस्मिन् सूत्रे खलादिभ्यः इनिः वक्तव्यः इति, खलादिभ्यः इनित्रिकट्यजश्चः इति सूत्रे इनिग्रहणम् अकृत्वा गोरधात्रकट्यचौ इत्येवं सूत्रं कृत्वा खलादिभ्यः इनि इति पृथक् कर्तव्यम् इत्यर्थः। तत्र एवं कश्चन वार्तिककारस्य मतं भिन्नमस्ति। तत्र कथं करणीयम्? इनित्रकट्यचश्च इति सूत्रे इनिग्रहणं न कृत्वा गोरथात्रकट्यचौ इति सूत्रं भवतु इति तस्य मतं, वार्तिककारस्य। किं मतं? गोरथात्रकट्यचौ इति, इनि तत्र मास्तु इति। गोशब्दात् रथशब्दात् च त्रकट्यचौ इति भवतु। तदनन्तरं खलादिभ्य इनि इति भिन्नं सूत्रं भवतु, खलादिगणः भवतु इति वार्तिककारस्य मतं। खलादिगणः भवतु भिन्नं, तस्मात् इनि प्रत्ययः भवतु इति सूत्रद्वयं भवतु भिन्नं भिन्नम् इति वार्तिककारस्य मतं। तदेव तत्र वदति, पश्यतु, इनित्रकट्यचश्च इति सूत्रे इनिग्रहणम् अकृत्वा गोरथात्रकट्यचौ इत्येवं सूत्रं कृत्वा खलादिभ्यः इनिः इति पृथक् सूत्रं कर्तव्यम् इति एतस्य वार्तिकस्य आशयः। खलादिभ्य इनिः वक्तव्यः इत्यस्य आशयः एषः। सामान्याशयः न, किञ्चित् भिन्नता अस्ति अत्र अन्यवार्तिकापेक्षया। अत्र वार्तिकस्य भिन्नार्थः किञ्चिदस्ति। तत्र पुनरपि एकवारं पश्यामः वयम्। इनित्रकट्यजश्च इति सूत्रे इनिग्रहणम् अकृत्वा तत्र इनि मास्तु, तस्मिन् स्थाने केवलं गोरथात्रकट्यचौ इति सूत्रं भवतु इति एवं सूत्रं कृत्वा खलादिभ्यः इनिः इति पृथक् कर्तव्यम् इति आचार्यस्य मतः। तर्हि तस्मिन् गणे केचन अन्ये शब्दाः अपि भवितुमर्हन्ति। तेन अन्येषां, यदा डाकिनी, कुटुम्बिनी इत्यादि आकृतिगणः भवति, अत्र अन्ये शब्दाः भवन्ति इति। अर्थात् खलादिगण पठितशब्देभ्यः इनि प्रत्ययः वक्तव्यः इत्यर्थः। इनि प्रत्ययः भवति। डाकिनी इति अस्ति, डाकिनी इति अमरचित्रकथायां काचिदस्ति डाकिनी इति। अहं बाल्यकाले तत्र कॉमिक्स मध्ये दृश्यते डाकिनी इति। डाकी इति वस्तुतः डाक इति अस्ति। डाक इत्युक्ते काली देवता अस्ति, काली देवतायाः अनुचर्यः राक्षस्यः डाक इति उच्यते। डाक, काली देवतायाः किमस्ति?
कालीदेवतायाः डाग इति अनुचर्यः, डाग इति राक्षसीनां समूहः तत्र, तदेव वस्तुतः डाग इति इत्युक्ते डाकानां समूहः इत्यर्थे डाक शब्दात् इन् प्रत्ययः, डाकानां समूहः नाम डागो नाम राक्षसीनां समूहः इत्यर्थे डाग शब्दात् इन् प्रत्ययः, काली देवता, देवतायाः अनुचर्यः डाग, डाक डाक शब्दात् इन् यस्य चेत् अकारलोपः, डाक इन्, डाकिन्, डाकिन् इति शब्दः, डाकिन्, डाकिन् इति, डाकिन् इति प्रातिपदिकम्, डाकिन् इति प्रातिपदिकम्। नकारान्त शब्दः अस्ति इति कृत्वा ङीप्, ऋन्नेभ्यो ङीप् इति सूत्रेण ङीप् प्रत्ययः, ऋन्नेभ्यो ङीप् इति ङीप् प्रत्ययः। तर्हि डाकिन् ई, डाकिन् ई, डागिनी, डाकिन् ई, डागिनी। एवं डागिनी इति प्रातिपदिकं, सुप्रत्यये तस्य लोपे डागिनी इति शब्दः। एवमेवं कुटुम्बिनी इति शब्दः, कुटुम्बिनी इति शब्दः, कुटुम्बिनी इति शब्दः कुटुम्बानां समूहः, कुटुम्बानां समूहः इत्यर्थे कुटुम्बिनी इति शब्दः, कुटुम्बानां समूहः इति कुटुम्बशब्दात् इन् अनेन वार्तिकेन, कुटुम्बशब्दात् कुटुम्ब इन्, कुटुम्ब इन् यस्येति च इति अकारलोपः, कुटुम्ब इन्, कुटुम्बिन्, कुटुम्बिन्। पुनः प्रातिपदिकं ऋन्नेभ्यो ङीप् इति सूत्रेण, ऋन्नेभ्यो ङीप् इति सूत्रेण किं भवति, ङीप्। तर्हि कुटुम्बिन् ई, कुटुम्बिनी इति अर्थः, कुटुम्बिनी इति कुटुम्बानां समूहः इत्यर्थे कुटुम्बिनी इति शब्दः, आकृतिगणोऽयम्। इनित्रकट्यजस् इति सूत्रेण सह अत्र वस्तुतः तस्य समूहः इति तत्र प्रकरणं समाप्तम्, तत्र प्रकरणं तत्र समाप्यते। इदानीं पुनः अग्रिमः विषयः तत्र आरभते, विषयो देशे इति सूत्रम्। षष्ठ्यन्तात् अणादयः, सामान्यसूत्रमस्ति, षष्ठ्यन्तात् अणादयः स्युः अत्यन्तपरिशीलिते अर्थे स च देशः, स चेत् देशः, अर्थात् अत्यन्तप्रसिद्ध, अत्यन्तपरिशीलिते इत्युक्ते अत्र अत्यन्तपरिशीलिते इत्युक्ते तत्र सूत्रे विषयः इति शब्दः, विषयशब्दस्य अर्थः अस्ति अत्यन्तपरिशीलिते इति, विषयो नाम अत्यन्तपरिशीलितः इत्यर्थे। अत्यन्तपरिशीलितः इत्युक्ते कः अर्थः, अत्यन्तपरिशीलितः इत्युक्ते तत्र विषयः इति, विषयशब्दस्य जनपदम् इत्यर्थः अस्ति, इन्द्रियग्राह्यवस्तु इति अर्थः अस्ति, निश्चितस्थानम् इत्यर्थः अस्ति, एवमेवं भिन्नभिन्न अर्थेषु तस्य प्रयोगः भवति। किं विषयः इति, अत्र विषयः इति देशवाचक, निश्चितस्थानम् इत्यर्थे विषयः इति शब्दः, प्रसिद्धः, अत्यन्तप्रसिद्धः इत्यर्थः। अत्र विषयशब्दस्य अत्यन्तः प्रसिद्धः इत्यर्थे विषयः देशे, विषयो देशे अत्यन्तप्रसिद्धे देशवाचके, देशे अर्थे किं भवति, तत्र अण् प्रत्ययः भवति इति। विषयम् अभिलक्ष्य कोऽपि शब्दात् देशवाची भवति चेत् विषयम् अभिलक्ष्य इति तस्य प्रसिद्धिं
अभिलक्ष्य प्रसिद्धिम् अभिलक्ष्य यः कोऽपि देशवाचकः शब्दः भवति तस्य षष्ट्यन्तात् अणादयः प्रत्ययाः भवन्ति इत्यर्थः। विषयो देशे समूह इति निवृत्तं तस्य इति अनुवर्तते। पश्यतु, समूहः इति निवृत्तं, समूहः निवृत्तम् अर्थात् एतावत्पर्यन्तं समूहार्थे आसीत्, इदानीं समूहः इति नास्ति, तस्य इति अनुवर्तते, तस्य समूहः इति। तस्य विषयः इत्यर्थे, तस्य विषयः इत्यर्थे प्रथमोच्चारितात् षष्ट्यन्तात् प्रत्ययाः स्युः इति लभ्यते। सूत्रार्थस्य सामान्य स्वरूपं मनोरमाकारः कथयति। किमस्ति? तस्य विषयः इत्यर्थे, तस्य विषयः अत्यंत प्रसिद्धार्थे प्रथमोच्चारितात् षष्ट्यन्तात् प्रत्ययाः स्युः इति लभ्यते। तदाह षष्ट्यन्तात् इति अत्र सूत्रे उक्तं खलु, षष्ट्यन्तात् इति अणादयः स्युः। अनन्तरं विशेषशब्दं याचष्टे, विशेषशब्दस्य विवरणं करोति। विशेषशब्दं याचष्टे किम्? अत्यन्त परिशीलिते अर्थे इति। कस्मिन् अर्थे विशेषशब्दः? अत्यन्त परिशीलिते अर्थे इति। तत्र अस्ति देवदत्त विषयः अनुवाकः इत्यत्र तथा दर्शनात् इति भावः। अर्थात् कथं कुत्र दृश्यते विशेषशब्दस्य अत्यन्त परिशीलिते इति? देवदत्त विषयकः अनुवाकः इति तद् भिन्नमस्ति। तदनन्तरम् अत्यन्त परिशीलितार्थमिति तस्य प्रत्युदाहरणसन्दर्भे वयं चर्चां कुर्मः। तत् किञ्चित् पार्श्वे स्थापयतु। तस्य तत्र देश इति तद् भिन्नं प्रत्युदाहरणमपि भवति। कारणं सामान्यतः परिशीलितार्थः इति तत्र दृश्यते। कुत्र? देवदत्तविषयः अनुवाकः, सः कोऽपि अत्यन्तं परिशीलनं कृतवान् इत्यर्थे दृश्यते। तर्हि तत्र अतिव्याप्तिः स्यात्। अर्थात् अत्र विशेषशब्दस्य अत्यन्तपरिशीलितः अर्थः स्वीक्रियते चेत् अन्यत्र अतिव्याप्तिः स्यात् इति कृत्वा आचार्यः सचेतिति। अत्र कः अर्थः अस्ति? सः अत्यन्तपरिशीलितः अर्थः देशश्चेदिति। अर्थात् यत्र देशार्थे गम्यमाने, देशार्थे गम्यमाने इति विशेषविवरणं करोति आचार्यः। किं करोति? विशेषविवरणं करोति। किं विशेषविवरणं करोति? सः अत्यन्तपरिशीलितः अर्थः देशश्चेत्, अर्थात् देशवाचकः चेत् तत्र भवति। एवं च समन्वयं करोति। एवं च अत्यन्तपरिशीलिते देशे गम्ये प्रत्ययाः स्युः इति फलितम् इति सूत्रार्थः। समन्वयः एवं भवति। अत्यन्त परिशीलिते देशे गम्ये, देशवाचके गम्ये किं भवति? प्रत्ययाः स्युः इति। अत्यन्तपरिशीलिते इत्युक्ते अत्यन्तप्रसिद्धे इत्यर्थः। अत्यन्तपरिशीलिते इति अत्र प्रसिद्धे इत्यर्थः। पश्यतु, विशेषशब्दस्य भिन्न भिन्न अर्थः अस्ति। विशेषशब्दः हि अयं क्वचित्, पश्यतु, ग्रामसमूहात्मके जनपदे वर्तते। विशेषशब्दस्य प्रयोगः कुत्र भवति? ग्रामसमूहात्मके जनपदे वर्तते। तद्यथा सामन्तस्य राज्ञः विषयः अनेन लब्ध इति क्वचित् इन्द्रियग्राह्यो वर्तते। अर्थात् सामन्तस्य राज्ञः विषयः अनेन लब्ध इति क्वचित् इन्द्रियग्राह्ये वर्तते, इन्द्रियग्राह्ये अपि भवति। तद्यथा चक्षुर्विषयः रूपम् इति। चक्षुः विषयः रूपमिति